नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मण विरचितात् सारावली नाम ज्योतिषग्रन्थात् 18 अध्यायात् समुद्धृतः 12तमः श्लोकः एव अहमत्र पठामि। भवन्तः प्रथमं श्लोकमिमं पठन्तु। नित्योद्विग्नो रोगी भिक्षां भुङ्क्ते गृहात् गृहं गत्वा जीर्णमलीमसवासा रविकुज बुध जीव रविपुत्रैः। अत्र श्लोकेऽस्मिन् जातः नरः कीदृशः भवति इति आचार्यः विशदीकरोति। योगेऽस्मिन् पञ्चग्रहयोगे 2 ग्रहो शुभग्रहो इतरे ग्रहाः पापग्रहाश्च। अत्र शुभग्रहयोः बुध गुरु आगच्छतः, पापग्रहाणां मध्ये रवि कुज शनयश्च आगच्छन्ति। एषः योगः सुयोगः न भवति। योगेऽस्मिन् असमीचीनत्वमेव द्रष्टुं शक्यते, समीचीनयोगः न भवति। अयं योगः इति भवन्तः जानन्तु। अत्र योगेऽस्मिन् जातः नरः कीदृशः भवति? सः नित्य उद्विग्नः भवति इत्यर्थः। सः उद्वेगी भवति, सदा सः उद्वेगयुक्तः नरः भवति इत्यर्थः। अतः अस्मात् परं सः कीदृशः भवति? गृहात् गृहं प्रति सः भिक्षाटनार्थं याचयति, सः याचयन्नेव स्वजीवितं नयति इत्यर्थः। गृहात् गृहं प्रतिगृहं गत्वा स्वस्य उदरपूरणार्थं सः भिक्षां याचयति, तादृशः नरः भवति। अत्र पञ्चग्रहयोगे जातः नरः भवति इति आचार्यः विशदीकरोति। अतः परं सः जीर्णमलीमसवासः भवति। जीर्णं च मलीमसं च वासः यस्य सः जीर्णमलीमसवासः। अस्य वस्त्रधारणरीतिः एव आचार्येण अत्र वदति। अतः सः समाजे समूहे स्वजनैश्च परित्यक्तः भवति इत्यर्थः। एषः योगः सुयोगः न भवति। धन्यवादः।